अधुना प्रश्न प्रष्टुम अवकाश अस्ति उत्तरयामि संवत्सरः इत्युक्ते किम् संवत्सरः इदानीं वयं यथा प्रति युगादि पर्वणि एकैकं संवत् एकैकः संवत्सरः परिवर्तनं भवति न्यू इयर इति यथा आंग्लभाषायां वदन्ति जनवरी मासस्य परन्तु हिन्दूनां अनुसारेण युगादिः नूतनवर्षं तत्र प्रतिवर्षं एकैकः संवत्सरः परिवर्तितः भवति अधुना संप्रति प्लवः इति संवत्सरः अस्ति एकवर्ष वर्षं इत्येव अर्थः अस्तु अग्रे प्रातिपदिकं जानन्ति एव अतः तत्र अपेक्षा नास्ति इति मन्ये यदि अस्ति अहं सूचयामि भिन्नम् अस्ति चेत् सूचयामि अस्तु पाठस्य आंग्लभाषायाम् अर्थं रघुनंदन महोदयः वदति सागरं परितः जलानि सन्ति सम्यक् आम् उदयते उदेति इत्यपि शक्यते प्रश्नः उदयते इति आसीत् द्वयोः अपि समानः एव अर्थः तत्र अमरकोशः इति ग्रन्थः मया सूचितः तत्र भिन्नभिन्नवर्गाः भवन्ति उदाहरणार्थं स्वर्गवर्गः इति आदिमः वर्गः तत्र देवतानां पर्यायपदानि एवं स्वर्गस्य पर्यायपदानि एवं प्रतिवर्गं सन्ति अत्र सर्वमपि एकत्र एव लभ्यते अत्र अद्य यद्यत् पठितवन्तः सूर्यः रात्रिः इत्यादि एकत्र एव लभ्यन्ते इति एकस्मिन् वर्गे एव लभ्यन्ते इति वक्तुं न शक्यते भिन्नभिन्नवर्गेषु भवन्ति उदाहरणार्थं कालवर्गः तत्र रात्रिः इत्यस्य लभ्यते अथवा अकारादिक्रमेण भवन्तः अन्वेषणं सर्च् कुर्वन्ति चेत् तत्र श्लोकं ते निर्दिशन्ति ऐप् अपि वर्तते अमरकोशस्य प्ले स्टोर् मध्ये ऐप् अस्ति तत्रापि द्रष्टुं शक्नुवन्ति वाट् इस् द मीनिङ्ग् आफ् षष्टि संवत्सर षष्टि मीन्स् 60 देर् आर् 60 संवत्सरास् इन् हिन्दू भारतीयपद्धतौ 60 संवत्सरास् आर् देर् सो षष्टि संवत्सराः अस्तु अग्रे प्रातिपदिकं योजयिष्यामि तत्र विसर्गस्य उच्चारणं कथमिति कस्यचित् महोदयस्य प्रश्नः अस्ति तत्र षष्टि संवत्सरे एव प्रभवः विभवशुक्लः प्रभवो विभवशुक्लः यदा एकवारं दर्शयिष्यामि अथवा अत्रैव पश्यामि विसर्गस्य अनन्तरं पकारः अथ पवर्गः अथवा कवर्गः भवति चेत् तस्य उच्चारणे कश्चन व्यत्यासः भवति अथवा सकारः अस्ति चेत् उदाहरणार्थम् अत्र पश्यन्तु अत्र कवर्गः अस्ति की इति क इति कवर्गः प्लवङ्गः कीलकः सौम्यः सकारः अस्ति इति कारणात्
सकार द्वयम् उच्चारणीयम् प्लवंगः कीलकः सौम्यः इति उच्चारण विषये इतो अग्रे अग्रिम कक्षासु वदामि अत्र द्रष्टुं शक्नुवन्ति बहुधान्यः प्रमाथि पवर्गः अस्ति अत्र बहुधान्यः प्रमाथि च तत्र यथा यफ इति उदाहरणार्थम् आंग्लभाषायाम् उच्चारयामः तथा फ फकारः उच्चारणीयः किञ्चित् बहुधान्यः प्रमाथि च विक्रमो वृषवत्सरः चित्रभानुस्वभानुश्च तारणः पार्थिवो व्ययः अत्रापि पकारः अस्ति विसर्गस्य अनन्तरं पकारः अस्ति अतः तारणः पार्थिवो व्ययः इति भवति अस्तु तत्र पुस्तके सिद्धार्थी इति अस्ति परन्तु सिद्धार्थो रौद्रदुर्मति इति साधुप्रयोगः पर्यायपदम् इत्युक्ते सिनोनिम् सम्यक् लोचनम् लोचनम् नयनम् इत्यस्य अपि शक्यते विरुद्धार्थकपदम् अपोजिट् वर्ड् विधुः इत्युक्ते चन्द्रः तत्र पर्यायपदे वयं दृष्टवन्तः विना इत्यपि विना इति यदा प्रयोगं कुर्मः तदा द्वितीया अपि शक्यते तृतीया अपि शक्यते जलं विना मीनः न जीवति अथवा जलेन विना मीनः न जीवति इति तत्र पुस्तकस्य सॉफ्ट कॉपि निमित्तं सुरसरस्वती सभा तत्रैव एकवारं पृच्छन्तु भगिनि मम एक प्रश्न अस्ति हा महोदय अभ्यासे पंचम प्रश्न अस्ति इतरवचने इतरवचनद्वयम् इन्दोः पञ्चमी विभक्ति षष्ठी विभक्ति उभय विभक्ति उभयमपि शक्यते तत्र इन्दोः इन्दुभ्याम् इन्दुभ्यः आम् सत्यम् साधु साधु थैंक यू गोः इति उच्चारणम् गौः गावौ गावः गो इति शब्दः गौः इति प्रथमा विभक्तिः एकवचनम् धेनुः नमस्ते भगिनि नमस्ते गौः होकार लास्ट ಅಲ್ಲಿ ಹೋ ಬರುತ್ತೆ ಆಮೇಲೆ ಗೋ ಹೋ ಅಧೇನು ಹೋ ಉಕಾರ ಬರುತ್ತೆ ಯಾವ ಯಾವ ಟೈಮ್ ಅಲ್ಲಿ ಯಾವ ಯಾವದನ್ನ ನಾವು ಬಳಸಬೇಕು ವಿಸರ್ಗದ ವಿಸರ್ಗ ಶಬ್ದಾನುಗುಣಂ ವಿಸರ್ಗ ಭವತಿ ಅತ್ರ ಗೌಹು ಗೌಹು ಯಾ ಗೌಹೋ ಪ್ರಥಮ ವಿಭಕ್ತೌ ಗೌಹು ಇತಿ ಅಸ್ತಿ ಗೌಹು गोः गोभ्यां गोभ्यः तत्र ओकारः अस्ति अतः गोः इति भवति
थैंक यू अस्तु तर्हि अग्रिम बुधवासरे कक्षा न भविष्यति अस्तु पुनः मिलामः धन्यवादः नमस्ते मैडम नमस्ते संवत्सर श्लोके दुंदुभि रुधिरोद्गारी इति भवति न आमां तत्र दुंदुभि आम दुंदुभि ईकारान्त स्त्रीलिंग न न दुंदुभि इति ओके हां हां ईकारान्त एव दुंदुभि ओके नमस्ते नमस्ते महोदय प्रश्न अस्ति आम अष्टम प्रश्न तत्र द्वितीय प्रश्नः विदोः प्रकाशः सुखीयः हां तत्र दोषम् अस्ति वा कुत्र इन्दोः प्रकाशः स्वकीयः विदोः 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 अष्टम क्वेश्चन अष्टमं प्रथममेन वा रेख रेखांकित पदम् अवलम्ब्य तत्र द्वितीय क्वेश्चन विदोः प्रकाशः सुखीयः तत्र प्रश्नः प्रश्ननिर्माणं करणीयं विदोः इति षष्ठी विभक्तिः तत्र विदोः प्रकाशः सुखीयः दोषम् अस्ति अस्ति किल विदोः प्रकाशः परकीयः आम् अत्र प्रश्ननिर्माणं तैः पृष्टं खलु सम्यक् किन्तु तत्र दोषम् अस्ति इति अहं चिन्तयामि आमां सम्यक् अवलोकनविधिः सम्यक् अस्ति परन्तु अत्र प्रश्नः निर्मातव्यः अतः कस्य प्रकाशः स्वकीयः अर्थानुदृष्ट्या दोषः अस्ति धन्यवादः महोदय अस्तु भगिनी संवत्सर मीनिंग इज अ इयर ऑफ द नेम गिवन टू द इयर एवरी ईच इयर आम सत्यम ओके धन्यवाद भगिनी साधु विरुद्धार्थ पदम दुष्टः भवति असा दुष्टः आम तत्र आम दुष्टम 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 वदाम शक्तो हा मास्तु दुष्टः इत्येव स्वीकुर्मः धन्यवाद अस्तु समापयामः अग्रिमसप्ताहे विरामः अस्ति इति शब्दान् धातुरूपाणि च मा विस्मरन्तु कण्ठस्थीकुर्वन्तु अस्तु धन्यवादः